यचोदयात् वाचं कृष्णगं सरस्वतेगं सवितारं च वाजनं पावकानः सरस्वती वाजे वाजनैवते यज्ञं वसुधिया वासुः गुरुब्रह्मा गुरुविष्णुः गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः श्रीगुरुभ्यो नमः हरिः ओम देवस्य गृहे गृहे देवस्य गृहे गृहे मुनयो मुनयो गृहे गृहे मुनयः मुनयो वसन्ति मनयोर्मनयोर्वसन्ति वसन्ति देवानां वसन्ति देवानां कवयो देवानां कवयः कवयः पार्थिवास कवयः पार्थिवास इति पार्थिवासः देवागिदं इदं मे इदमिदं मे सुमनस्यमानो मे सुमनस्यमानो दिवि सुमनस्यमानो दिवि देवा दिवि देवा वसवो देवा वसवः वसवो दीर्घं वसवो दीर्घमायुरायु दीर्घमायुः ओम हिरण्यवर्णां हरिणीं सुवर्णरजितस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीर्गुणपजामिनीं यस्यां हिरण्यं विन्द्येयं कामस्वं पुरुषाणम् अश्वपूर्वां प्रथमज्ञां हस्तिनाथ प्रबोधिनीं श्रियं देवीमुपह्वये श्रीमादेवी जुषतां तां सोऽस्मितां हिरण्यप्राकारां मात्रां करन्तीं सुप्तां तर्पयन्तीं पद्मे स्थितां पद्मवतां त्वामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसाध्वरण्टीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्पेण शतां त्वां वृणे त्वादित्यरत्ने तपसोऽधिजातो वनस्पतिस्तवृक्षोऽधविल्वः तस्य फलां तपसां तप्तमायां तरायाश्च बाह्या लक्ष्मीः उपहितुपरां देवसनकीर्तिस्य मणिनासः प्रादुर्भूतोऽस्तुरास्त्वेऽस्मिन् कीर्तमर्थं ददातु मे शुक्लभासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिवसवृद्धिं च सर्वात्मने गृहातु गन्धद्वारां दुराधर्गां नित्यपुष्टां गरीषणीं ईश्वरीं सर्वभूतानां त्वामिहोपप्रियेष्यं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसङ्का भवातूतिं वाच सत्यमसीमहि वसूनां रूपमन्दस्य मयश्री श्रियतां यतः कर्तमे न प्रजा भूतामयसम्भव कर्तमां श्रियं वासय मे कुले मातरं पद्ममालिनीं मापसृजन्तु सिद्धां चिक्लीतवसमे